अथ शान्तिकरणम्। ॐ शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविताय संयोः शन्न इन्द्रा पूषणा वाजसातौ शन्नो भगः शमुनः शंसो अस्तु शन्नः पुरन्धिः शमु सन्तु रायः शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पुरुजातो अस्तु शन्नो धाता शमुधर्तानो अस्तु शन्न उरूची भवतु स्वदाभिः शन्रोदसी बृहती शन्नो अद्रिः शन्नो देवानां सुहवानि सन्तु शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनाशं शन्नः सुकृतान् सुकृतानि सन्तु शन्न इषिरो अभिवातु वातः शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षं दृशयेनो अस्तु शन्न ओषधिर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु विष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वष्टाग्नाभिरिह शृणोतु शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणः शमु सन्तु यज्ञाः शन्नः स्वरूणां मितयो भवन्तु शन्नः प्रस्वः शं वस्तु वेदिः शन्नः सूर्य उरुचक्षा उदेतु शन्नश्चतस्रः प्रदिशो भवन्तु शन्नः पर्वतान् ध्रुवयो भवन्तु शन्नः सिन्धवः शमु सन्त्वापः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्काः शन्नो विष्णुः शमुपूषाणो अस्तु शन्नो भवित्रं शं वस्तु वायुः शन्नो देवः सविता त्रायमाणः शन्नो भवन्तूषसो विभातिः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्न क्षेत्रस्य पतिरस्तु शम्भुः शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सह धीभिरस्तु शमभिषाचः शमुरातिषाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः शन्नः सत्यस्य पतयो भवन्तु शन्नो अर्वन्तः शमु सन्तु गावः शन्नर्भवः सुकृतः सुहस्ताः शन्नो भवन्तु पितरो हवेषु शन्नो अज एकपाद्देवो अस्तु शन्नो हिर्बुध्न्यः शं समुद्रः शन्नो अपान्नपात्पेरुरस्तु शन्नः प्रश्निर्भवतु देवगोपा। इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुष्पदे शन्नो वातः पवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु अहानि शम्भवन्तु नः शन्रात्रिः प्रतिधीयतां शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। द्यौशान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापश्शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतमदीनाः स्याम शरदशतं भूयश्च शरदशतात्। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति। दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विधतेषु धीराः। यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं। येन यज्जस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजूंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः। यस्मिंश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुषारथिरश्वानि वयं मनुष्यान्नीयते भीषुभिर्वाजिन इव। हृत्प्रतिष्ठं यदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। स नः पवस्व शङ्गवे शञ्जनाय शमर्वते शन्राजन्नोषधीभ्यः। अभयन्नः करत्यन्तरिक्षमभयं द्यावा पृथिवी उभे इमे। अभयं पश्चाद्दभयं पुरस्तादुत्तराद्दधराद्दभयन्नो अस्तु। अभयं मित्राद्दभयममित्राद्दभयं जाताद्दभयं परोक्षात्। अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु। इति शान्तिकरणम्। ॐ शान्तिः शान्तिः शान्तिः।